श्री गुरुभ्यो नमः। हरि ओम। मातृभ्यो नमः, पितृभ्यो नमः, मातापितृभ्यो नमः, श्रीमात्रे नमः। शिवः शक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुम् अपि अतस्त्वाम् आराध्यां हरिहर विरिञ्चादिभिः अपि प्रणन्तुं स्तोतुं वा कथम् अकृतपुण्यः प्रभवति। शिवः शक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुम् अपि अतस्त्वाम् आराध्यां हरिहर विरिञ्चादिभिः अपि प्रणन्तुं स्तोतुं वा कथम् अकृतपुण्यः प्रभवति। तनीयांसं पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलं वहत्येनं सौरिः कथमपि सहस्रेण शिरसाम् हरः संक्षुध्यैनं भजति भसितोद्धूलनविधिं। దీన్ని విడదీస్తే భజతి భసితో ధూళన విధిం. ఈరోజుకి రెండయ్యాయి. మిగతావి మళ్ళీ ఆదివారం నాడు మిగతా రెండు చెప్పుకుందాం. వారానికి 2 శ్లోకాలు చెప్పుకుందాం.